सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन नाविकः तेन सह आसीत् तदीयः पुत्रः। उभौ अपि समुद्रे नौकायाम् उपविश्य नौकाम् अग्रे नेतुं प्रयासं कुरुतः। उभाभ्याम् अपि बलेन नौदण्डः चाल्यते, तथापि नौका अग्रे न सरति। बलवन्तः तरङ्गाः वेगेन आगत्य नौकां प्रहरन्ति। ततः नौका पृष्ठतः एव सरति स्म। श्रान्तः पुत्रः नौदण्डचालनं परित्यज्य पितरम् उक्तवान्, तात, अहो कष्टम्, अहं तु नितरां श्रान्तः अस्मि। महतः श्रमस्य अनन्तरमपि नौका तु अग्रे न गच्छति एव। तरङ्गाः अद्य प्रबलाः सन्ति, अतः एवं भवति, नौदण्डं चालयन्नेव अवदत् पिता। एवं चेत् अद्य अग्रे गमनं न सम्भवेत् इति भाति। अद्य गृहं गच्छामः, पुत्रः अवदत्। तदा पिता दूरस्थां नौकां दर्शयन् अवदत्, वत्स, तत्र दूरे पश्य, काचित् नौका प्रशान्ततया जले प्लवते तत्र। तां नौकां पश्यन् अवदत् पुत्रः, आम्, अल्पं कम्पनमपि न दृश्यते तस्याम्। आम्, इदानीं सा तां दशां प्राप्तवती अस्ति इति तु सत्यं, किन्तु इतः पूर्वं तया अपि अस्मान्नौकया इव तरङ्गाघातः सोढाः एव। पुत्रः पितुः मुखम् आश्चर्येण दृष्टवान्। पिता कथनम् अनुवर्तितवान्, वत्स, समुद्रस्य गभीरता यावत् वर्धेत तावता प्रमाणेन तरङ्गाघातः अपि न्यूनः भवेत्। गभीरस्थलप्राप्तिपर्यन्तमपि प्रयत्नः न परित्यक्तव्यः। ये शान्तस्थितिं प्राप्तवन्तः ते सर्वे सहस्रशः प्रयत्नान् कृतवन्तः एव। तेषां वैशिष्ट्यं नाम ते कदापि स्वप्रयत्नं न परित्यक्तवन्तः। श्रमः अधिकः भवेत् इति यः प्रयत्नान् परित्यजेत् सः कदापि अग्रे न गच्छेत्, स्थिरस्थितिं न प्राप्नुयात् च। पुत्र, नौकाविषये या नीतिः सा एव अन्विता भवति जीवने अपि। यः प्रयत्नकारणात् भीतः भवेत् सः कदापि अग्रे न गच्छेत्, प्रगतिं न प्राप्नुयात्, सुस्थितिं च न लभेत। अतः प्रयत्नः कदापि न परित्यक्तव्यः। पुत्रः विना प्रतिवचनं पुनरपि नौदण्डचालने मग्नः अभवत्।